श्रीपाद श्रीवल्लभ त्वम् सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राय क्लेशहारिन्सुकीर्ते घोराकष्टाद्दुद्धास्मान् नमस्ते नो माता त्वम् पिताप्तोऽधिपस्त्वम् त्राता योगक्षेमकृत् सद्गुरुस्त्वम् त्वम् सर्वस्व प्रभो विश्वमूर्ते घोराकष्टात् उद्धरास्मान्नमस्ते पापन्तापम् व्याधिमाधिञ्च दैन्यम् भीतिम् क्लेशम् त्वम् हराशु त्वधन्यम् त्रातारन्नो वीषयीशास्तजूर्ते घोरा कष्टा दुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तु देव त्वम् कुर्वात्रेयानुग्रहम् पूर्णराते घोरा कष्टाद्घ्रास्मा नमस्ते धर्मे प्रीतिम् सन्मतिम् देवभक्तिम् सत्सङ्गाप्तिम् देहि भुक्तिम् च मुक्तिम् भावासक्तिम् चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते श्लोक पञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे भक्त्या स श्री भवे